ॐ श्री गणेशाय नमः। भगवते श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ शिवध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्यं वशानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्री सांब सदाशिवाय नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा जाश्च चतुष्पदास्त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः शूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वे खां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयति दैवन्तदुसुप्तस्य तथैव इति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीखिणो यज्ञे कृण्वन्ति विदधे खुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयते ऋषुभृवार्जिनैव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोश्येहा भवत् पुनः ततो विख्वं विक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो हजज्ञिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्य कल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवाजज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः
कृताः देवा जदज्ञन्तन्वानानबध्नन् पुरुखं पशुं जदनेन जदनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः शचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीशते लक्ष्मी सपत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओम ओम भूः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यवौतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्सस्तवै शिवाङ्गिरित्रताङ्कुरुमाहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिघक अहिंस सर्वाञ्जं भयः सर्वास्य जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखागुं हेडैमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम जाश्चते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्व विश्वतः अथौजैखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्ष सते खुदे निशीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानोक्षन्तमुत मानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वेखुरीरिखः मानो वीरानिद्रभाविनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये श्यामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नस्य त्रया भुवदूती सदा वृधः सखा कया सचेष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्नौत्याभिप्रमन्दसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो वस्तुदिपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरिखतु अहानि सम्भवन्तु नः शगुं रात्रिः प्रतिधीयताम्
शन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा शविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि जच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे जो वह शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामुवो जशयाय जिन्वथ आपो जनजथाचनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुं हमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतीः प्रदिशः शन्तु महजम् ओम विष्णोरराटमशि विष्णोः वैष्णवथेस्तो विष्णोः शिवरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम शिशुवदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुव जद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदा जाश्च चतुष्पदा स्त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः शूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन्
जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदधे खुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः साम जजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयते ऋषुभृवार्जिन इव हृत्प्रतिष्ठं यदजिरञ्ज विष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतः स्मृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोष्येहा भवत् पुनः ततो विख्वङ्गक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातु अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जेके चोभयादतः गावो हजज्ञिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्य कल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवाजज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः शचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीशते लक्ष्मी शपत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओम ओम भूः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवै शिवाङ्गिरित्रताङ्कुरुमाहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगत्
यदयक्ष्मगुं सुमना अशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिघक अहिंस सर्वाञ्जं भयः सर्वास्य जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखागुं हेडैमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम जाश्चते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्व विश्वतः अथौ जैखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्ष सते खुदे निशीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानौक्षन्तमुत मानौक्षितं मानो वधिः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वे खुरीरिखः मानो वीरानुद्रभाविनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये श्यामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मेतद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानस्य त्रया भुवदूती सदा वृधः सखा कया सचेष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्नौत्याभिप्रमन्दसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे शञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वरजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नः कनिक्रतद्देवः पर्जन्यो अभिवरिखतु अहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयतां शन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा शुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि जच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे जो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामुवो जशयाय जिन्वथ आपो जनजथाचनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्ष्यामहे धृते द्रिगुं हमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्
हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतीः प्रदिशः शन्तु मह्यम् ॐ विष्णोरराटमशि विष्णोः वैष्णवथेस्तो विष्णोः शूरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम शिवो नाम शिशुवदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव शवितर्दुरितानि पराशुव जद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंग्रसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंग्रसेनाभिखिञ्चति हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदा जाश्च चतुष्पदास्त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः शूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदधे खुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयते ऋषुभिर्वार्जिनैव हृत्प्रतिष्ठं यदजिरं च विष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतस्पृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोष्येहा भवत् पुनः ततो
विख्वं व्यक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुखः स जातु अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावो हजज्ञिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्य कल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवाजज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञन्तन्वानानबध्नन् पुरुखं पशुं जदनेन जदनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः शचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीशते लक्ष्मी सपत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं इष्णन्निखाण मुम्मयिखाण सर्वलोकं मयिखाण हरिः ओम ओम भूः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुं गिरिसन्तहस्ते बिभर्सस्तवै शिवाङ्गिरित्रताङ्कुरुमाहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमित्यगदयक्ष्मगुंसुमना अशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिघक अहिंस सर्वाञ्जम्भयः सर्वास्य जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखागुं हेडैमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जाश्च ते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्व विश्वतः अथौजैखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्ष सते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानोक्षन्तमुत मानोक्षितं मानो वधिः
पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोके तनये मानयायुखिमानो गोखुमानो अस्वेखुरीरिखः मानो वीरानिद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये श्यामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मेतद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानस्य त्रया भुवदूती सदा वृधः सखा कया सचेष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्नौत्याभिप्रमन्दसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वरजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरिखतु अहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमाशविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि गच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे जो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामुवो जशयाय जिन्वथ आपो जनजथाचनः यवहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमामित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्ष्यामहे धृते द्रिगुं हमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतीः प्रदिशः शन्तु महजम् ॐ विष्णोरराटमशि विष्णोः वैष्णवथेस्तो विष्णोः शूरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽतघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम शिवो
नामाशिष्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसिः निवर्तयाम्यायुखेनाद्याय प्रजननाय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुव जद्भद्रं तन्नयाशुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखाम् एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः शूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैव इति दूरङ्गमञ्ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृणवन्ति विदधे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयते ऋषुभिर्वार्जिन इव हृत्प्रतिष्ठं यदजिरञ्च विष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतस्पृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोष्येहा भवत् पुनः ततो विख्वं विक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जगिरे छन्दागुंसि जगिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जेके चोभयादतः गावो हजगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्ष्यन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्य कल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत
वसन्तोष्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानानबध्नन् पुरुखं पशुं जदनेन जदनेमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः शचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीशते लक्ष्मी सपत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओम ओम भूः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुं गिरिसन्तहस्ते बिभर्सस्तवै शिवाङ्गिरित्रताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिघक अहिंस सर्वाञ्जं भयः सर्वास्य जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखागुं हेडैमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम जाश्चते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्नस्य जाइखव आभुरस्य निखङ्गधिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्व विश्वतः अथौजैखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्ष सते खुदे निशीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानोक्षन्तमुत मानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वेखुरीरिखः मानो वीरानुद्रभाविनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये श्यामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नस्य त्रया भुवदूती सदा वृधः सखा कया सचेष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्नौत्याभिप्रमन्दसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वरजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुंशन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो
अभिवरेखतु अहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा शविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि जच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे जो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामुवो जशछयाय जिन्वथ आपो जनजथाचनः यवहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुं हमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतीः प्रदिशः शन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः वैष्णवथेस्तो विष्णोः शूरशि विष्णो ध्रुवो शि वैष्णवशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम शिवो नाम शिशुवदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव शवितर्दुरितानि पराशुव जद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्टसुशान्तिर्भवतु नमः पार्वतीपतये हर हर महादेव यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्री रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रियतां न मम ओम श्री सांब सदाशिवार्पणमस्तु हर हर महादेव हर हर महादेव हर हर महादेव श्री हरेश्वराय नमः ओम।